ओंकारो बिंदु संयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं तुभ्यं ओंकाराय नमो नमः। गुरु ब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। ध्यानमूलं गुरोर्मूर्ति पूजामूलं गुरोर्पदं मंत्रमूलं गुरोर्वाक्यं मोक्षमूलं गुरोर्कृपा। ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्ति द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वधी साक्षीभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। मन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। जंदारु ब्रह्ममूर्ति प्रणवतनुदरं सर्ववेदान्तसारं भक्तानां कल्पवृक्ष भवजलतरणी सर्वतत्त्वानुतत्त्वं योगीनां हंसतत्त्वं हरिहरनमितं श्रीपति वैष्णवानां शैवानां भैरवश्च पशुपति परमशक्तितत्त्वं च शाक्तं बौद्धानां बुद्धसाक्षात् वृषभजतिवर जैनसिद्धान्तसारं तं देव पातु नित्यं कलिकलुषहरं नीलशैलाधिनाथम्। अथ श्रीमद्भागवत महापुराणं सप्तमस्कन्धः प्रथमोऽध्यायः। ओम श्री गणेशाय नमः। ओम नमो भगवते वासुदेवाय। नारद युधिष्ठिर संवाद एवं जय विजयों का कथा। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं। निगमकल्पतरोर्गलितं फलं सुखमुखातमृतं द्रवसंयुतं पिबतं भागवतं रसमालयं मुहुर्मुहुरसिका भुवि भावुकाः। राजोवाच समः प्रियः सुहृद्ब्रह्मन् भूतानां भगवान् स्वयम् इन्द्रस्यार्थे कथं दैत्यान् अवधीत् विषमो यथा। न ह्यस्यर्थ सुरगणैः साक्षात् निःश्रेयसात्मन नैवासुरेभ्यो विद्वेषो नोद्वेगश्चासु गुणस्य हि। इति न सुमहाभाग नारायणगुणान् प्रति संशय सुमहान् जात तद्भावंश्चित्तुमर्हति। श्रीशुक उवाच साधुकृष्णं महाराज हरेश्चरितमद्भुतं यद्भागवतमाहात्म्यं भगवद्भक्तिवर्धनं गीयते परमं पुण्यं ऋषिभिर्नारदादिभिः नत्वा कृष्णाय मुनये कथयिष्ये हरेः कथाम्। निर्गुणोऽपि ह्यजो व्यक्तो भगवान् प्रकृते परः सोमाया गुणमाविश्य बाध्यबाधकतां गतः। सत्त्वं रजतम इति प्रकृतेर्नात्मनो गुणा न तेषां युगपत्राजन् रासो उल्लासो एव वा। जयकाले तु सत्त्वस्य देवर्षीन् राजसो सुरान् तमसो जक्षरक्षांसि तत्कालानो गुणो भजत्। ज्योतिरादिर्भावा भाति संघातान्न विविच्यते
विद्यन्त्यात्मानमात्मस्थं मथित्वा कवयुन्ततः यदा शिश्रुक्षुः पुरात्मनपरो रजः सृजत्ते स पृथक् स्वमायया सत्त्वं विचित्रासु ऋरङ्सुरेश्वरः सयिष्यमाण स्तमैरयत्यसौ कालं चरन्तं सृजति स आश्रयं प्रधानपुंभ्यां नरदेव सत्यकृत् जयेश राजन् अपि काल ईशिता सत्त्वं सुरानेकम् इव वैदयत्यतः तत्प्रत्यनेकान् असुरान् सुरप्रियो रजस्तमस्कान् प्रमुणित्युरुश्रवः अत्रैवोदाहृतः पूर्वम् इतिहासः सुरर्षिणा प्रीत्या महाक्रतौ राजन् पृच्छते जातशत्रवे दृष्ट्वा महाद्भुतं राजा राजसूये महाक्रतौ वासुदेवे भगवती सायुज्यं चेदिभुभुजः तत्रासीनं सुरऋषिं राजा पाण्डुसुतः क्रतौ पप्रच्छ विस्मितमना मुनीनां शृण्वतामिदम् युधिष्ठिर उवाच अहो अत्यद्भुतं ह्येतत् दुर्लभैर्कान्तिनामपि वासुदेवे परे तत्त्वे प्राप्तिश्च यस्य विद्विषः एतत् वेदितुमिच्छामः सर्व एव वयं मुने भगवन् निन्दयावेनो द्विजैस्तमसि पातितः दमघोष सुतः पाप आरभ्य कलभाषणात् सम्प्रत्यं वर्षिगोविन्दे दन्तवक्रस्तदुर्मतिः सपतरो सकृद्विष्णुं यद्ब्रह्म परमव्ययं स्वित्रो न जातो जिह्वायां नान्धं विविशतुस्तमः कथं तस्मिन् भगवती दूरवग्रहधामनि पश्यतां सर्वलोकानां लयम् इयतु रञ्जसा एतत् भ्राम्यति मे बुद्धिर्दीपार्चिरिव वायुना गृह्येतत् अद्भुततमं भगवान् तत्र कारणम् श्रीशुक उवाच अराज्ञस्तद्वच आकर्ण्य नारदो भगवान् ऋषिः तुष्टः प्राह तमाभास्य शृण्वता तत्सद्य कथा नारद उवाच निन्दन तव सत्कारन् अपकारार्थं कलेवरं प्रधानपरयो राजन् अविवेकेन कल्पितम् हिंसा तदभिमानेन दण्डपारुष्योर्यथा वैषम्य इह भूतानां ममाहमिति पार्थव जन्मीबद्धोऽभिमानोऽयं तद्वधात् प्राणिनां वध तथा न तस्य कैवल्यात् अभिमानोऽखिलात्मनः परस्य दमकर्तृर्हि हिंसा केनास्य कल्प्यते तस्मात् वैरानुबन्धेन निर्वीर्येण निभयेन वा स्नेहात् कामेन वा जुञ्जात् कथञ्चित् नेक्ष्यते पृथक् यथा वैरानुबन्धेन मर्त्यस्तन्मयतां यात् न तथा भक्तियोगेन इति मे निश्चिता मतिः कीटः ते संस्कृतारुद्धः कुड्यायां तमनुस्मरन् संग्रभय योगेन विन्दते तत्स्वरूपताम् एवं कृष्णे भगवती मायामुनिजैश्वरे वैरेण पुतपापाम्नं स्तमापुरनुचिन्तया कामाद्वेषात् भयात् स्नेहात् यथा भक्तेश्वरे नर आवेश्य तदगं हित्वा बहवस्तद्गतिं गता गोप्यः कामात् भयात् कंसो द्वेषात्यादात्याद्यादयो नृप सम्बन्धात् कृष्णयो स्नेहात् जूयं भक्त्या वयं विभो कथमोऽपि न वेनः स्यात् पञ्चानां पुरुषं प्रति तस्मात् केनाप्युपायेन मनः कृष्णे निवेशयेत् मातृस्य श्रेयोवर्षेद्यो दन्तवक्रश्च पाण्डव पार्षदप्रवरो विष्णुर्विप्रशापात् पदाच्युतो युधिष्ठिर उवाच कीदृशः कस्य वा शापो हरिदासविमर्शनः
अश्रद्धेय इव भाति हरेराकान्तिनां भवः देहेन्द्रियसुहीनानां वैकुण्ठपुरवासिनां देहसम्बन्धसम्बन्धम् एतं दाख्यातुमर्हसि। नारद उवाच एकदा ब्रह्मणः पुत्रा विष्णुर्लोकं जदृच्छया सनन्दनो दासनन्दनादयो जग्मुश्चरन्तो भुवनत्रयम् पञ्चषडध्यायानार्भावा पूर्वेषामपि पूर्वजा दिग्वासस शिशुन्मत्वा द्वास्तौ तान् प्रत्यसेदताम् असपन् कुपिता एवं युवां वासन्नतार्हत रजस्तमोभ्यां रहिते पादमूले मधुद्विषः पापिष्ठामासुरीं योनिं बालिशौ जातमास्वतः एवं सप्तौ स्वभवनात् पतन्तौ तैः कृपालुभिः प्रोक्तौ पुनर्जन्मभिर्वां त्रिभिर्लोकाय कल्पताम् जज्ञाते तौ द्वितीयः पुत्रो दैत्यदानववन्दितो हिरण्यकशिपुर्ज्येष्ठो हिरण्याख्योऽनुजस्ततः हतो हिरण्यकशिपुर्हरिणा सिंहरूपिणा हिरण्याख्यो धरोद्धारे बिभ्रतासौ करं वपुः हिरण्यकशिपुः पुत्रं प्रह्लादकेशवप्रियं जिह्वासुरकरुणाना जातना मृत्युहेतवे सर्वभूतात्मभूतं तं प्रशान्तं समदर्शनं भगवत् तेजसा स्पृष्टं नाशक्वघ्नन्त्युमुद्गमैः ततस्तौ राक्षसौ जातौ केशिन्यां विश्रवः श्रुतौ रावणः कुम्भकर्णश्च सर्वलोकपतापनो तत्रापि राघवो भूत्वा न्यहन्न शापमुक्तये रामवीर्यं श्रोष्यसि त्वं मार्कण्डेयमुखात् प्रभो तावेव क्षत्रियो जातौ मातृस्वस्त्रात्मजौ तव अधुना शापनिर्मुक्तौ कृष्णचक्रहतां हसौ वैरानुबन्धतीव्रेण ध्यानेनाच्युतसात्मतां नीतौ पुनर्हरेः पार्श्वं जग्नत्रुर्विष्णुपार्षदो युधिष्ठिर उवाच विद्वेषो दयिते पुत्रे कथमासीन्मात्मनि ब्रूहि मे भगवन्जेन प्रह्लादस्याच्युतात्मता इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे प्रह्लादचरितोपक्रमे प्रथमोऽध्यायः जैमस्यापि रणेभङ्गो मुनेऽपि मतिभ्रमं यदि शुद्धम् अशुद्धं वा मम दोषो न विद्यते। श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु।